श्रीमहाकाल शनि मृत्युञ्जय स्तोत्रम्। सत्यव्रताय सत्याय नित्यसत्याय ते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्नि नक्तञ्चरश्चैव वरुण्याय मयूनकान् मुहूर्ताश्च दक्षहस्ता नखेषु भावये नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये। वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते। गिरिसाहिर्बुधन्यपूषा जपस्द्रष्टांस भावयेत्। राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते। ऊर्ध्ववामहस्तनखेश वन्यग्रह निवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च। रविवारं ललाटे च नसेद्भीमदृशे नमः। सोमवारं नसेदास्ये नमो मृतप्रियाय च। भौमवारं नसेत्स्वान्ते नमो ब्रह्मस्वरूपिणे। मेढ्रं नसेत् सौम्यवारं नमो जीवस्वरूपिणे। वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे। भृगुवारं मलद्वारे नमः प्रलयकारिणे। पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते। घटिका नसेत् केशेषु नमस्ते सूक्ष्मरूपिणे। कालरूपं नमस्तेस्तु सर्वपापप्रणाशकः। त्रिपुरस्य वधार्थायं शम्भुजाताय ते नमः। नमः कालशरीराय कालनुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय ते नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कारणं सर्वदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकालमृत्युहरण अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालरूपेण संसार भक्ष्यन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालस्यावसगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरम्। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भु कालात्मा ग्रहदेवता। चण्डीशो रुद्रडाकिन्या क्रान्तचण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः। चण्डीशः सुखसंयुक्तो जिह्वया ललितः पुनः सतजस्तामसी शोभी स्थिरात्मा विद्युतायुतः। नमोऽन्तो मुनिरित्येष शनितुष्टिकरः शिवे। आद्यन्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः। यः पठे शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्युर्भयं नैव शतवर्षावधि प्रिये। ज्वरः सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुका दिवासौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत्। जन्म रक्षे च यदा सौरीर्जपेदेतत्सहस्रकम् वेधदेवामवेधेवा जपेदुद्ध्रसहस्रकम्। द्वितीये द्वादशे मन्दे तनौ वा चाष्टमेऽपि वा तत्तद्राशौ भवेद्यावत् पठेतावधिनावधि। चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्ने से दशावन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया। शतमेकं त्रियं वाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत्। महाकालालये पीठे यथवा जलसन्निधौ पुण्यक्षेत्रे अश्वत्थमूले तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहम्। परं स्वस्तयनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधम् कालक्रमेण कथितं न्यासक्रम समन्वितं। प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयम्। नाग्नितो न जलाद्वायोर्देशे देशान्तरेऽथवा न काले मरणं तेषां नापमृत्यु भयं भवेत्। आयुर्वर्षतं साग्रं भवन्ति चिरजीविनः नातः परतरं स्तोत्रं शनितुष्टिकरं महत्। शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं। तस्मात् सर्वप्रयत्नेन यदेच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित्। सत्यव्रताय सत्याय नित्यसत्याय ते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्निनक्तञ्चरश्चैव वरुण्यायमयोनकान् मुहूर्ताश्च दक्षहस्त नखेषु भावये नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये। वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते। गिरिसाहिर्बुधन्यपूषा जपस्द्रष्टांस भावयेत्। राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते। ऊर्ध्ववामहस्तनखेश वन्यग्रह निवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च। रविवारं ललाटे च नसेद्भीमदृशे नमः। सोमवारं नसेदास्ये नमो मृतप्रियाय च। भौमवारं नसेत्स्वान्ते नमो ब्रह्मस्वरूपिणे। मेढ्रं नसेत् सौम्यवारं नमो जीवस्वरूपिणे। वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे। भृगुवारं मलद्वारे नमः प्रलयकारिणे। पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते। घटिका नसेत् केशेषु नमस्ते सूक्ष्मरूपिणे। कालरूपं नमस्तेस्तु सर्वपापप्रणाशकः। त्रिपुरस्य वधार्थायं शम्भुजाताय ते नमः। नमः कालशरीराय कालनुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय ते नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कारणं सर्वदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकालमृत्युहरण अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालरूपेण संसार भक्ष्यन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालस्यावसगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरम्। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भु कालात्मा ग्रहदेवता। चण्डीशो रुद्रडाकिन्या क्रान्तचण्डीश उच्यते। विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीशः सुखसंयुक्तो जिह्वया ललितः पुनः। सतजस्तामसी शोभी स्थिरात्मा विद्युतायुतः। नमोऽन्तो मुनिरित्येष शनितुष्टिकरः शिवे। आद्यन्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः। यः पठे शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्युर्भयं नैव शतवर्षावधि प्रिये। ज्वरः सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुका। दिवासौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत्। जन्म रक्षे च यदा सौरीर्जपेदेतत्सहस्रकम्। वेधदेवामवेधेवा जपेदुद्ध्रसहस्रकम्। द्वितीये द्वादशे मन्दे तनौ वा चाष्टमेऽपि वा तत्तद्राशौ भवेद्यावत् पठेतावधिनावधि। चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्ने से दशावन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया। शतमेकं त्रियं वाथ शतयुग्मं कदाचन। आपदस्तस्य नश्यन्ति पापानि च जयं भवेत्। महाकालालये पीठे यथवा जलसन्निधौ पुण्यक्षेत्रे अश्वत्थमूले तैलकुम्भाग्रतो गृहे। नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहम्। परं स्वस्तयनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधम्। कालक्रमेण कथितं न्यासक्रम समन्वितं। प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयम्। नाग्नितो न जलाद्वायोर्देशे देशान्तरेऽथवा न काले मरणं तेषां नापमृत्यु भयं भवेत्। आयुर्वर्षतं साग्रं भवन्ति चिरजीविनः। नातः परतरं स्तोत्रं शनितुष्टिकरं महत्। शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितम्। तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित्। सत्यव्रताय सत्याय नित्यसत्याय ते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्निनक्तञ्चरश्चैव वरुण्यायमयोनकान् मुहूर्ताश्च दक्षहस्ता नखेषु भावये नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्षदृष्टये वक्राय चातिक्रूराय नमस्ते वामदृष्टये। वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते। गिरिसाहिर्बुधन्यपूषा जपस्द्रष्टांस भावयेत्। राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते। ऊर्ध्ववामहस्तनखेश वन्यग्रह निवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च। रविवारं ललाटे च नसेद्भीमदृशे नमः। सोमवारं नसेदास्ये नमो मृतप्रियाय च। भौमवारं नसेत्स्वान्ते नमो ब्रह्मस्वरूपिणे। मेढ्रं नसेत् सौम्यवारं नमो जीवस्वरूपिणे। वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे। भृगुवारं मलद्वारे नमः प्रलयकारिणे। पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते। घटिकानसेत् केशेषु नमस्ते सूक्ष्मरूपिणे। कालरूपं नमस्तेस्तु सर्वपापप्रणाशकः। त्रिपुरस्य वधार्थायं शम्भुजाताय ते नमः। नमः कालशरीराय कालनुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय ते नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादि महाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कारणं सर्वदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकाल मृत्युहरण अपमृत्यु निवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालरूपेण संसार भक्ष्यन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालस्यावसगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरम्। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भु कालात्मा ग्रहदेवता। चण्डीशो रुद्रडाकिन्या क्रान्तचण्डीश उच्यते। विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीशः सुखसंयुक्तो जिह्वया ललितः पुनः। सदजस्तामसी शोभी स्थिरात्मा विद्युतायुतः नमोऽन्तो मुनिरित्येष शनितुष्टिकरः शिवे। आद्यन्ते अष्टोत्तरशतं मनुमेनं जपेन्नरः यः पठे शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्युर्भयं नैव शतवर्षावधि प्रिये। ज्वरः सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुका दिवासौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत्। जन्म रक्षे च यदा सौरीर्जपेदेतत्सहस्रकम् वेधदेवामवेधेवा जपेदुद्ध्रसहस्रकम्। द्वितीये द्वादशे मन्दे तनौ वा चाष्टमेऽपि वा तत्तद्राशौ भवेद्यावत् पठेतावधिनावधि। चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्ने से दशावन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया। शतमेकं त्रियं वाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत्। महाकालालये पीठे यथवा जलसन्निधौ पुण्यक्षेत्रे अश्वत्थमूले तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहम्। परं स्वस्तयनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रम समन्वितं। प्रातः काले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयम्। नाग्नितो न जलाद्वायोर्देशे देशान्तरेऽथवा न काले मरणं तेषां नापमृत्यु भयं भवेत्। आयुर्वर्षतं साग्रं भवन्ति चिरजीविनः। नातः परतरं स्तोत्रं शनितुष्टिकरं महत्। शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितम्। तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं कथनीयं महादेवी नैवा भक्तस्य कस्यचित्। श्रीमार्तण्ड भैरव तन्त्रे महाकाल शनि मृत्युञ्जय स्तोत्रम् श्री शनैश्चरार्पणमस्तु। ॐ श्री शनिदेवाय नमः।